ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं जागृतो दृष्ट्वा युद्धाय समुपस्थितौ दैवदत्त समागम्य दृष्टुमप्यागतोरणम् उपहम्य अब्रवीत् रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजेष्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षय्यं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्तनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मकोगेशा तेजस्वी रश्मिभावनः एष देवान् सुरगणान् लोकान् पादिकपस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दप्रजापतिः महेन्द्रो धनदक्कालो यमस्योमो यमां पितरो वशवस्साध्या यश्विनो मरुतो मनुः वायुर्वह्नि प्रजा प्राण ऋतुकर्ता प्रभाकरः आदित्य सविता सूर्य खगभूष कपस्तिमान् स्वर्णशत्रु शोभानोर्हिरण्यरेता दिवाकरः हरिदस्व सहस्रार्चि सप्तसप्ति मरीचिमान् तिमिरोन्मदन सम्भुद्वष्टा मार्ताण्डांसुमान् हिरण्यगर्भ शिशिर स्तपनो भास्करो रविः अग्निगर्भो शिशिरपुत्र शङ्खशिशिरनाशनः व्योमनामत्तमो भेदी ऋक्यजुषामपारः गणं वृष्टि अमां मृत्यो विन्ध्यवीधि प्लवङ्गमः आतपी मण्डले मृत्यु पिङ्गलः सर्वस्थापनः कविर्विश्वो महातेजो नक्तसर्वभवोद्भवः नक्षत्रग्रहधाराणाम् अधिमो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन् नमस्तुते नमः पूर्वाय करे पश्चिमाक्रिये नमः ज्योतिर्गणानां पति दिनाधिपतये नमः जय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांसो आदित्याय नमो नमः नमो उग्राय वीराय सारङ्गाय नमो नमः नमो पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मे चाना सुदेचाय सूर्यायादित्यवशसे पार्श्वदे सर्वपक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मिदात्मने ऋतघ्नघ्नाय देवाय ज्योतिषाम्पते नमः तप्तसामिकराभाय वर्णये विश्वकर्मणे नमस्तमोदिस्विघ्नाय हृदये लोकसाक्षिणे नासायत्येष वैभूतं तदेव श्रुतिप्रभुः पायत्येष तपत्येष वशत्येष कपस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष शैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाच्च कृतश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः येन मापत्सु कृतेषु कान्तारेषु पयेषु च कीर्तयन् पुरुषः कच्चिन्न वसीदिति राघव पूजयस्वैन मेघाक्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं दत्त्वा युद्धेषु विजयिष्यसि अस्मिञ्चने महाबाहो रावणं त्वं वदिष्यसि एवमुक्ता ददागस्यो जगाम च यथागतम् एतत् कृत्वा महातेजो नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवप्रियदात्मवान् आदित्यप्रेक्ष परमर्शमात्वान् त्रासम्य सुदुर्बुधा धनुराधाय वीर्यवान् रावणं प्रेक्ष इष्टात्मा युद्धाय सम्भवागमत् सर्वयद्येन महदा वदीदस्य सदोभवत् अतरवरवतन्निरीक्ष रामं मुदितमना परमं प्रेक्ष्यमानः निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्वरेति। ओम मित्राय नमः, ओम रवे नमः, ओम सूर्याय नमः, ओम पाणवे नमः, ओम ककाय नमः, ओम भूषणाय नमः, हिरण्यगर्भाय नमः, मरीच्ये नमः, आदित्याय नमः, सवित्रे नमः, अर्काय नमः, भास्कराय नमः, ओम साया सुचलांबा समेत सूर्यनारायण स्वामिने नमः। ओम मित्राय नमः, ओम रवे नमः, ओम सूर्याय नमः, ओम पाणवे नमः, ओम ककाय नमः, ओम भूषणाय नमः, हिरण्यगर्भाय नमः, मरीच्ये नमः, आदित्याय नमः, सवित्रे नमः, अर्काय नमः, भास्कराय नमः, ओम साया सुचलांबा समेत सूर्यनारायण स्वामिने नमः। ओम मित्राय नमः, ओम रवे नमः, ओम सूर्याय नमः, ओम पाणवे नमः, ओम ककाय नमः, ओम पुष्णाय नमः, हिरण्यगर्भाय नमः, मरीचे नमः, आदित्याय नमः, सवित्रे नमः, अर्काय नमः, भास्कराय नमः, ओम साया सुचलांबा समेत सूर्यनारायण स्वामिने नमः।